ओडगु द्वितीय स्कंदः अतः पंचमोऽध्यायः 5th chapter from श्लोका 1 नारद उवाच देवदेव नमस्तेस्तु भूतभावन पूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम् यद्रूपं यदधिष्ठानं यतः सृष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं ह्येतद्भवान् वेद भूतभव्यभवत् प्रभुः परामलकवद्विश्वं विज्ञानावसितं तव यद्विज्ञानः यदाधारः यत्परस्त्वं यदात्मकः एकसृजसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसेतानि न परा भावयन् स्वयम् आत्मशक्तिम् अवष्टभ्य ऊर्णनाभिरिवाक्लमः नाहं वेद परं ह्यस्मिन्ना परं न समं विभो नामरूपगुणैर्भाव्यं सदसत् किञ्चिदन्यतः न भवानचरद्घोरं यत्तपस्सु समाहितः
येन खेदयसे नस्त्वं पराशङ्कां प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर विजानीहि यतैवेदम् अहं बुद्ध्येनुशासितः ब्रह्म उवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितम् यदहं चोदितः सौम्य भगवद्वीर्यदर्शने नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः अविज्ञाय परं मत्त एतावत्त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहम् यथार्कोऽग्निर्यथा सोमः यतर्क्षग्रहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुम् विलज्जमानया यस्य स्थातुमीक्षापथे मुनुयात् विमोहिता विकथन्ते ममाहम् इति दुर्धियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासु
वासुदेवात् परो ब्रह्मन् न चान्योऽर्थोऽस्ति तत्त्वतः। नारायण परा वेदा देवा नारायणाङ्गजः। नारायण परा लोका नारायण परामखाः। नारायण परो नारायण परो योगः नारायण परं तपः। नारायण परं ज्ञानं नारायण परा गतिः। तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः। सृज्यन् सृजामि सृष्टोऽहम् ईक्षयैवाभिचोदितः। तत्त्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः। इति सर्गनिरोधेषु गृहीता मायया विभोः। कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः। बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः। स एष भगवान् लिङ्गैः त्रिभिरेभिरदोक्षजः। स्वलक्षितगत ब्रह्मन् सर्वेषा मम च ईश्वरः। कालं कर्मस्वभावं च मायेशो मायया स्वया।
आत्मन् यदृच्छया प्राप्तं विबुभूरुषु पाददे कालाद् गुणव्यतिकरः परिणाम स्वभावतः कर्मणो जन्ममहतः पुरुषाधिष्ठितात् भूत् महतस्तु विकुर्वाणाद्रजः सत्त्वोपबृंहितात् तमः प्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तः विकुर्वन् समभूत्त्रिधा वैकारिकस्तैजसश्च तामसश्चेति यद्भिदा द्रव्यशक्तिः क्रियाशक्तिः ज्ञानशक्तिरिति प्रभो तामसाद् अपि भूतादेहे विकुर्वाणाद् अभून्नभः तस्य मात्रा गुणशब्दः लिङ्गं यद्दृष्टदृश्ययोः श्री हरये नमः। श्री हरे नमः। श्री हरे नमः। श्री हरे